वेदाक्षरसमाम्नायमधिगं न महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य ततोक्तिं परिभाव्य च वैयाकरणं सिद्धान्तकौमुदीम्। गतवर्गे वयं सहितसहाभ्यां चेति वक्तव्यम् इति वार्तिकपर्यन्तं चर्चां कृतवन्तः। तत्र हितेन सह सहितौ ऊरु यस्याः सा सहितोरुः सहेते इति सहौ ऊरु यस्याः सा इति सहोरुः यद्वा विद्यमानवचनस्य सहशब्दस्य ऊर्वतिशयप्रतिपादनाय प्रयोगः इति तावत्पर्यन्तं वयं ह्यः दृष्टवन्तः। इदानीम् अग्रे गच्छामः। सप्ज्ञायाम् इति सूत्रमस्ति। सप्ज्ञायाम् इति सूत्रम्। सप्ज्ञायाम् इति सूत्रम् अग्रे अस्ति। तत्र कद्रुकमण्डलोः सप्ज्ञायां स्त्रियाम् ऊङ् स्यात् इति सूत्रार्थः। एवमस्ति। सप्ज्ञायाम् इति एकपदं सूत्रमस्ति। तत्र अनुवर्ति अस्ति। तत् 26 तत्र पश्यामः एकक्षणम्। तत्र एवमस्ति। सप्ज्ञायाम् इति अस्ति। ऊङ् इति अनुवर्तते। कद्रुकमण्डलोः ऊङ् इति पूर्वसूत्रात् तत्र ऊङ्गुतः इति सूत्रं वयं जानीमः। अनन्तरं पुनः एकक्षणम्। ऊङ् इति अनुवर्तते। कद्रुकमण्डलोः इति तत्र सूत्रमस्ति। तत्पूर्वतनम् एकं सूत्रमस्ति। वैदिकविषयः अस्ति। तत्र वैदिकविषयः अस्ति इति कृत्वा तत्र कद्रुकमण्डलो छन्दसि इति सूत्रं। तस्मात् सूत्रात् कद्रुकमण्डलु इति शब्दद्वयं तत्र अनुवर्तते। तत्र कद्रुकमण्डलोः इति अनुवर्तते। तर्हि तत्र पश्यामः। ऊङ् इति अनुवर्तितम्। अनन्तरं कद्रुकमण्डलोः इति अनुपसर्जनात् इति तत्र अधिकारः तु चलत्येव। तर्हि कद्रु अनन्तरं कमण्डलु इति शब्दद्वयं। कद्रु इति शब्दात् कमण्डलु इति शब्दात् सप्ज्ञायाम् अर्थात् यस्य कस्यापि नाम इति अर्थे सप्ज्ञायां तत्र किं भवति ऊङ् प्रत्ययः भवति इति अस्ति। ऊङ् प्रत्ययः भवति। ऊङ् इति प्रत्ययः भवति स्त्रीत्व विवक्षायाम् ऊङ् प्रत्ययः भवति इति तस्य विवरणमस्ति। तत्र एवं बहु अधिकविवरणं किमपि नास्ति। संज्ञाविषये वयम् इतः पूर्वमपि दृष्टवन्तः। यदा गतसूत्रेपि एवमेव आसीत्। यदा इतः पूर्वमपि संज्ञार्थे वयं किं दृष्टवन्तः। बाह्वन्तात् संज्ञायाम् इति सूत्रमपि वयं पठितवन्तः। तत्र भद्रबाहु इति सूत्रम् इति उदाहरणमपि दृष्टवन्तः। एवमेव अत्रापि भवति। कद्रु इति कस्यापि नाम भवति। भवन्तः जानन्ति कद्रु इति तत्र कद्रु इति का अस्ति। कद्रु इति एतेषां सर्पमाता अस्ति खलु। कद्रु सर्पाणां नागानां माता इति अस्ति। तत्र कद्रु इति शब्दः अस्ति। कस्य
एतेषां यद् यदा कथायामस्ति एवं यदा रामायणमहाभारतादिकथासु तत्र सर्पाणां माता इति संज्ञा अस्ति, तत् कद्रु इति। तर्हि कद्रूः इति भवति तस्याः। तर्हि तत्र कद्रुकमण्डलुशब्दाभ्यां संज्ञायां कद्रुकमण्डलुशब्दाभ्यां संज्ञायां विषये स्त्रियाम् ऊङ् प्रत्ययः भवति इति अस्ति। तत्र तावदेव तत्र वक्तव्यमस्ति। नामवाचकशब्दः नाम अस्ति, संज्ञा अस्ति कद्रु इति, कमण्डलु इति अपरस्याः नाम। कमण्डलु इति कस्यचित् एवमस्ति, कश्चन मृगविशेषः अस्ति कमण्डलु इति, पात्रविशेषः अस्ति। तस्मिन् अर्थे तु तत्र तस्य तु कमण्डलु इति अस्ति। कमण्डलु इति शब्दः अस्ति, यदा ऋषीणां हस्ते यत् पात्रं भवति तद् कमण्डलु इति वदति तत्र। परन्तु तस्य तु किं नास्ति, तस्य स्त्रीलिङ्गे प्रयोगः नास्ति। अस्त्री कमण्डलुकुण्डी इति अस्ति, तत्र तु तस्य स्त्रीलिङ्गे तस्य प्रयोगः न भवति, तत्र लौकिकप्रयोगे न भवति। संज्ञार्थे एव अयं प्रयोगः भवति कमण्डलुः इति। कमण्डलु इति कस्यापि मृगविशेषस्य नाम अस्ति तत्र। तर्हि एवं शब्दद्वयं भवति, कद्रूः कमण्डलुः इति। कद्रु कमण्डलु शब्दाभ्यां संज्ञायां विषये स्त्रियाम् ऊङ् प्रत्ययः भवति इति अस्ति। एतद् ऊङ् प्रत्यय विधायकसूत्रेषु अन्तिमं सूत्रं। तत्र प्रक्रिया इति तु विशेषतया किमपि तत्र द्रष्टव्यं नास्ति, वयं जानीमः। कद्रु इति प्रातिपदिकं भवति, कद्रु इति प्रातिपदिकं। तस्मात् ऊङ् प्रत्ययः भवति चेत् तत्र किं भवति, कद्रु इति अस्ति। कद्रु इति शब्दात् ऊङ् प्रत्ययः, तर्हि ऊङ् प्रत्ययः भवति चेत् सवर्णदीर्घः, तर्हि कद्रु इति भवति, कद्रु इति भवति। तस्मात् सुप्रत्ययः भवति चेत् सुप्रत्ययस्य लोपे एकवारं स्मरणार्थं वदामि। सुप्रत्ययस्य लोपे तत्र किं भवति, क्षम्यतां, सुप्रत्ययस्य ऋत्वे विसर्गे कद्रूः इति तत्र रूपं भवति। एवं प्रथम एकवचनम्। एवमेव कमण्डलुः इति रूपमपि अस्माभिः द्रष्टव्यमस्ति। कमण्डलु शब्दादपि एवमेव ऊङ् प्रत्ययः भवति। ऊङ् प्रत्ययः भवति चेत् तत्रापि एवमेव प्रक्रिया भवति, कमण्डलुः इति भवति। इति शब्दद्वयं। तेन सह एतत् सूत्रं तावदेव। एतद् लघुसूत्रमस्ति। संज्ञायां किम् इति प्रश्नः अस्ति, तत्पूर्वमेव मया उक्तं। संज्ञायाम् इति किमर्थं तत्र विशेषविधानं किमर्थम् इति पृच्छति। तत्र एतदस्ति, संज्ञायां तत्र नाम भवति चेदेव भवति, अन्यथा तु न भवति। कद्रुः कमण्डलुः तत्र अच्छन्दोर्थं वचनम् इत्यपि उक्तम्। अच्छन्दोर्थं वचनम् इत्युक्ते तत्र एतत् सूत्रं छन्दोभिन्न प्रयोगाय इत्युक्ते तत्र लौकिकप्रयोग संज्ञाप्रतीति, तत्र संज्ञाप्रतीतौ तत्र ऊङ् विधाननिमित्तम् इदं सूत्रम् आरब्धम् इति। अच्छन्दः अर्थम् अच्छन्दोर्थम् इति तत्र अर्थात् वैदिक इतर इत्युक्ते लौकिकप्रयोगेषु लौकिकप्रयोगे संज्ञाप्रतीति निमित्तं अस्य प्रयोगः इति तस्य आशयः। तदेव अच्छन्दोर्थं। छन्दः इति तत्र वेदार्थे तस्य प्रयोगः तावदेव तत्र वक्तव्यमस्ति। अच्छन्दोर्थम् इति कारणं तत्र पूर्वसूत्रमस्ति। पूर्वसूत्रे तु यदुक्तमस्ति तत्र किमस्ति, पूर्वसूत्रं नाम छन्दसि विषये एतद् आगतमस्ति। तत् पश्यतु, कद्रुकमण्डलु छन्दसि इति सूत्रमस्ति। तेन कारणेन तत्र लौकिकविषयः न उक्तः। तेन कारणेन इदं सूत्रं संज्ञायाम् इति सूत्रम् आरब्धम् इति मनोरमायामपि अस्ति। तत्र पूर्वसूत्रे छन्दसि इत्युक्तत्वात् लोके संज्ञायाम् अप्राप्तौ अयम् आरम्भः इति तस्य आशयः। पश्यतु, अत्र
एतत् पश्यतु पूर्वसूत्रे छन्दसि इति उक्तत्वात् लोके संज्ञायाम् अप्राप्ते अयम् आरम्भः कद्रुरिति नाकानां मातुः संज्ञा एतच्च महाभारतातो स्पष्टं कमण्डलूरिति कस्यचित् मृगस्य संज्ञा अत एव चतुष्पाद्योठन् इत्यत्र एतत् सर्वं तत्र पठनीयमस्ति भवद्भिः किमपि नास्ति तत्र अग्रिमं सूत्रमस्ति शार्गरवाद्यन्योङीम् इति अग्रिमं सूत्रम् शार्गरवाद्यन्योङीम् इति अग्रिमं सूत्रमस्ति तत्र अग्रिमं पश्यतु शार्गरवाद्यन्यो ङीम् इति अस्ति तत्र पश्यामः वयं सूत्रस्य विवरणं प्रति गच्छामः शार्गरवाद् शार्गरवाद् तत्र किं किम् अस्ति पदत्रयमस्ति शार्गरवाद् अन्यः अनन्तरं ङीम् इति पदत्रयं शार्गरवाद् अन्यः ङीम् इति पदत्रयम् अनुपसर्जनादिति अनुवर्तते ङीम् इति प्रत्ययविधायकं सूत्रम् ङीन् इति प्रत्ययविधायकं सूत्रमस्ति एतत् ङीन् इति प्रतिपा ङीन् इति वयं ङिप् ङीष ङीन् इति ङीन् इति प्रत्ययः स्त्रीप्रत्ययः तत्र केभ्यः ङीन् प्रत्ययः भवति तत्र शार्ङ्गरवादिगणः अस्ति शार्ङ्गरवादिगणः अस्ति गणपाठे तत्र शार्ङ्गरवादि एकक्षणं शार्ङ्गरवादिगणं पश्यामः तत्र केचन शब्दाः भवन्ति पश्यतु शार्ङ्गरवादिगणः अत्र इदानीं दृश्यते एतस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः इति अर्थः तत्र पश्यतु के शब्दाः सन्ति शार्ङ्गरव कापटव गौगुलव ब्राह्मण वैद गौत कामण्डलेय ब्राह्मकृतेय निच इत्यादि एते शब्दाः सर्वे तत्र शार्ङ्गरवादि गणपठित शब्दाः एतेभ्यः शब्देभ्यः इत्यर्थः एतेभ्यः शब्दे अत्रापि दत्तमस्ति भवन्तः द्रष्टुं शक्नुवन्ति अत्रापि अस्ति शार्ङ्गरवादि शब्दाः पश्यतु एते सर्वे शब्दाः तत्र एते भिन्न भिन्न अन्तशब्दाः सन्ति तत्र वात्स्यायन इत्यादि सर्वं शार्ङ्गरवादि गणपठित शब्दाः भवन्ति तेभ्यः शब्देभ्यः स्त्रीत्वविवक्षायां ङीन् प्रत्ययः भवति एवमेवं शार्ङ्गरवादि गणपठित शब्देभ्यः तथा अन्य प्रत्ययस्य आकारः यस्य अन्ते अस्ति तेभ्यः प्रातिपदिकेभ्यश्च अन्य प्रत्ययस्य आकारः तत्र पदत्रयं शार्ङ्गरवादि अन्यः ङीन् इति शार्ङ्गरवादि इत्यस्य पञ्चमी अस्ति वस्तुतः पञ्चमी तस्य लोपः अस्ति अतः लुप्तपञ्चमीकम् इति वक्तव्यमस्ति शार्ङ्गरवादि अन्यः इति अस्ति खलु तर्हि पृथक् पदमस्ति अन्यः इति षष्ट्यन्तमस्ति अजाद्यतः इति सूत्रात् अतः इति अनुवर्तते अन्यः इति षष्ट्यन्तस्य अन्वयः अन्यः यः अकारः इति अन्वयः करणीयः अन्यः यः अकारः इति तत्र भवति एवं तत्र जातेः इत्यस्य अपि अनुवृत्तिः भवति तर्हि तत्र किं भवति अकारान्तात् जातिवाचिनः इति अस्ति परन्तु जातिवाचिनः इति अत्र स्ट्रेस् न दत्तमस्ति काशिकाकारः शार्ङ्गरवादिभ्यः अनन्तेभ्यः प्रातिपदिकेभ्यः स्त्रियां ङीन् प्रत्ययः भवति इत्येव काशिकायाम् अस्ति परन्तु जातिग्रहणम् अत्र अनुवर्तते इति भिन्नं दत्तमस्ति पश्यतु अत्र तेन जातिलक्षणो ङीशनेन बाध्यते पुंयोगादाख्यायां यदि तत्र नै जातेरस्त्री विषयाद् अयोपदात् इति सूत्रेण यद् ङीष् भवति तस्य बाधा भवति अनेन सूत्रेण तर्हि तत्र शार्ङ्गरवादेः अन्यः यः अकारः तदन्तात् च जातिवाचिनः ङीन् स्यात् इति ङीन् प्रत्ययः अत्र अस्ति ङीन् प्रत्ययः विधीयते तर्हि तत्र वयम् अग्रे गच्छामः शार्ङ्गरवादिगणपठितशब्देभ्यः अन्यप्रत्ययान्तः शब्देभ्यः अत अन्यः अकारः अन्यप्रत्ययस्य अकारः यस्य अन्ते भवति तादृश प्रातिपदिकेभ्यः च किं भवति अर्थात् शार्ङ्गरवादिभ्यः
अञन्तेभ्यश्च प्रातिपदिकेभ्यः स्त्रियां ङीन् प्रत्ययः भवति इति उक्तम्। शार्ङ्गरवादेः अञः यः अकारः तदन्तात् च जातिवाचिनः ङीन् स्यात् इति तत्र सूत्रार्थः भवति। तत्र तावदुक्त्वा तत्र वयम् अग्रे गच्छामः। ङीन् स्यात् इति तत्र शार्ङ्गरव इति शब्दं स्वीकुर्मः। शृङ्गरोः अपत्यम् इति प्रयोगः भवति। शृङ्गरोः अपत्यम् इत्यर्थे तत्र किं भवति? शार्ङ्गरव शब्दः निष्पद्यते। शृङ्गरु शृङ्गरु इति कोऽपि भवति, तस्य अपत्यम् इत्यर्थे अण्प्रत्ययान्तः शब्दः ऋषिवाचकशब्दः स्यात् शृङ्गरु इति। शृङ्गरु अण् इति भवति चेत् तत्र किं भवति? आदिवृद्धि इत्यादिकं भूत्वा शार्ङ्गरु अ इति भवति। ऊर्गुणः इति गुणः भवति। तर्हि शार्ङ्गरो अ इति भवति। अवादेशे शार्ङ्गरव इति रूपं भवति। तत्र इति प्रातिपदिकं भवति। शार्ङ्गरव इति प्रातिपदिकं। शृङ्गरु शृङ्गरु इति शब्दात् अण् इति प्रत्ययान्तः शब्दः एषः। तर्हि तत्र शार्ङ्गरव इति भवति। तत्र वयं पश्यामः तत्र महत्वपूर्णं नास्ति सा प्रक्रिया। अस्माकं शार्ङ्गरव इति शब्दः अस्ति। अस्माकं हस्ते शार्ङ्गरव इति शब्दः। शार्ङ्गरव इति शब्दः भवति। शार्ङ्गरव इति भवति। शार्ङ्गरव इति अस्ति। शार्ङ्गरव इति शब्दात् कः प्रत्ययः? अत्र प्रत्ययः एषः नवीनः प्रत्ययः अस्ति। तत्र किमस्ति? ङीन् इति प्रत्ययः भवति। ङीन् इति प्रत्ययः भवति। रैट्। शार्ङ्गरव ङीन् इति स्थितेः तत्र किं भवति? शार्ङ्गरव शब्दात् शार्ङ्गरव शब्दः तत्र पुनः ङीन् प्रत्ययः अनुबन्धलोपे अनुबन्धलोपः भवति। अनुबन्धलोपः भवति चेत् तत्र किं भवति? ई इति भवति। शार्ङ्गरव ई इति भवति। शार्ङ्गरव ई इति भवति चेत् तत्र पुनः यस्येति च इति सूत्रेण तत्र किं भवति? शार्ङ्गरव शब्दात् अकारस्य लोपः भवति। अकारस्य लोपः भवति चेत् शार्ङ्गरव ई इति भवति। शार्ङ्गरव ई इत्युक्ते तत्र शार्ङ्गरवी इति भवति। रैट्। शार्ङ्गरवी इति शब्द प्रातिपदिकं भवति। शार्ङ्गरवी इति प्रातिपदिकात् सुप्पु प्रत्ययः भवति। सुप्पु प्रत्ययः भवति चेत् शार्ङ्गरवी इति शब्दः प्रातिपदिकं प्रातिपदिकात् शार्ङ्गरवी इति प्रातिपदिकं। तस्मात् सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रेण लोपे शार्ङ्गरवी इति तत्र प्रथम एकवचनं रूपं भवति। इति तत्र एवं सरला प्रक्रिया अस्ति। प्रक्रिया तु एवं किमपि नास्ति। पश्यतु, शार्ङ्गरव शब्दः एवं तस्य शार्ङ्गरवी इति प्रयोगः भवति। इति एकम् उदाहरणम्। एतत् प्रथमम् उदाहरणं कस्य? शार्ङ्गरवादिगणपठितशब्दस्य एकम् उदाहरणं दत्तमस्ति। तत्र अन्येपि शब्दाः एवमेवं द्रष्टव्याः। कापटवी इत्यादि शब्दाः सन्ति। पुनः अन्यप्रत्ययस्य अकारान्तस्य अपरमेकम् उदाहरणमस्ति। अन्यप्रत्ययस्य अकारान्तस्य अपरम् उदाहरणमस्ति। तत्र किमस्ति? तत्र बैदः इति रूपमस्ति। बैदः इत्यत्र बैदः इति कथं भवति? बैदः इति शब्दः अस्ति। यदि तत्र विदस्य अपत्यम् इति तत्र विदादिभ्यो अन्य अनृष्यानन्तर्ये भिदादिभ्यो अन्य इति सूत्रमस्ति। अनृष्यानन्तर्ये भिदादिभ्यो अन्य इति वयं तद्धितप्रकरणे पठितवन्तः। तत्र सूत्रमस्ति अनृष्यानन्तर्ये भिदादिभ्यो अन्य इति अन्यप्रत्ययः भवति। तर्हि विद इति शब्दात् अन्यप्रत्ययः भवति चेत् तत्र विद इति मूलशब्दः विद अनन्तरं तस्मात् अन्यप्रत्ययस्य अकारः। तर्हि आदिवृद्धिः भवति चेत् बैद इति भवति। आदिवृद्धिः भवति चेत् बैद इति भवति। एवं शब्दः भवति। बैद इति प्रातिपदिकं भवति। बैद इति यस्येति च इति अकारलोपे बैद इति प्रातिपदिकं भवति। तस्मात् अयम् ई प्रत्ययः। अत्र पश्यतु, अत्र बैद इत्यत्र
अत्र यस्य इति च इति अकारस्य लोपः भवति, दकारोत्तर अकारस्य लोपः भवति। अनन्तरम् अत्र यः अकारः दृश्यते एषः अकारः अन्यप्रत्ययस्य अकारः अस्ति, अन्यप्रत्ययस्य अकारः अस्ति। तदर्थम् अहं सूत्रम् उक्तवान्, अदृश्यानन्तर्ये विदादिभ्यो अन्य इति सूत्रमस्ति। विदस्य अपत्यमिति मनोरमायां दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। यद् पश्यतु, अत्र विदस्य अपत्यं स्त्री इत्यर्थः वैदि, अदृश्यानन्तर्ये विदादिभ्यो अन्य इति सूत्रेण गोत्रत्वेन जातित्वात् ङीषि प्राप्ते। अत्र जातिवाचकत्वमस्ति, गोत्रत्वमस्ति, गोत्रत्वमिति अस्ति, गोत्रत्वमस्ति इति कृत्वा तत्र किं भवति, तत्र ङीष् प्रत्ययः भवितुम् अर्हति। जातेरस्त्रीविषयात् अयोपधात् इति सूत्रेण अत्र ङीष् प्रत्ययः भवितुम् अर्हति। तं बाधित्वा अत्र ङीन् प्रत्ययः भवति, ङीन् प्रत्ययः भवति इति तस्य आशयः। तत्र ङीष् प्रत्ययस्य प्राप्ति भवति स्म, तस्य स्थाने अत्र किं भवति, ङीन् प्रत्ययः भवति। तर्हि तत्र एवं तत्र किं भवति, वैदि इति रूपं भवति। वैदि वैद इ इति स्थिते तत्र यस्य इति च इति सूत्रेण पुनः इकारस्य लोपः, तर्हि वैदि वैदि इति भवति। तस्मात् सुप्रत्ययस्य लोपः भवति चेत् पुनः वैदि इति तत्र वैदि इति प्रथमा एकवचनं रूपं भवति। एतावदेव तस्मिन् विषये वक्तव्यमस्ति। भेदः तु केवलं स्वरविषये भेदः भवति, अन्यत् किमपि नास्ति। केवलं यदा ङीष् प्रत्ययः भवति चेत् षित् भवति, अत्र तु किं भवति, नित् भवति इति भेदः। स्वरे एकं तु अन्तोदात्तः भवति इति तत्र भेदः भवति, अन्यत् किमपि तत्र बहुभेदः इति नास्ति। ङीन् इति नित् अस्ति, ङीन् इति प्रत्ययः नित् अस्ति, नकारः इत् भवति। नकारः इत् भवति चेत् नकारस्य संज्ञा, नकारः इत् भवति ङीन् इत्यत्र, ङीन् इत्यत्र नकारस्य इत् संज्ञा भवति इति कृत्वा तत्र किं भवति, तत्र नित् भवति चेत् नित्यादिर्नित्यम् इति एकं सूत्रमस्ति। नित्यादिर्नित्यम् इति स्वरविधायकं सूत्रं स्वरप्रक्रियायाम् अस्ति। नित्यादिर्नित्यम् इति सूत्रेण तत्र किं भवति, आद्युदात्तः भवति। यदि ङीष् प्रत्ययः भवति चेत् प्रत्ययस्वरस्य ततः अन्तोदात्तः भवति, प्रत्ययस्वरात् अन्तोदात्तः भवति इति भेदः। अत्र अन्तोदात्तः एकत्र विधीयते, आद्युदात्तः अपरत्र विधीयते इति अस्ति। तर्हि नित् अपेक्षितमस्ति, तत्र आद्युदात्तः अपेक्षितः, प्रथमस्य उदात्तस्वरः तत्र अपेक्षितः इति कृत्वा ङीषः बाधा, अनन्तरं ङीन् इत्यस्य विधि। तस्य कारणम् एतदस्ति। अन्यथा ङीष् इति ङीन् इति प्रक्रियायां यदा वयं पश्यामः तत्र अधिकभेदः न, भेदः एव नास्ति। तत्र यदा ङीष् भवति चेदपि शार्ङ्गरवि भवति, ङीन् भवति चेदपि शार्ङ्गरवि भवति। तर्हि पुनः किमर्थम् एतत् इति चेत् स्वरनिमित्तम् इत्याशयः। अग्रिमम् अस्मिन् प्रकरणे एकं गणसूत्रमस्ति। तत्र किमस्ति, नृनरयोर्वृद्धिश्च इति अस्ति। नृनरयोर्वृद्धिश्च इति एकं गणसूत्रमस्ति। नृनरयोर्वृद्धिश्च इति अत्र दृश्यते मनोरमायां। गणसूत्रमस्ति। नृशब्दः तत्र तदेव जातेः इत्यनुवृत्तेः पुंयोगे ङीषेव भवति। नृनरयोर्वृद्धिश्च इति गणसूत्रम् इति उक्तं। तत्र गणसूत्रम् एकं तत्र दत्तमस्ति। नृनरयोः इति नृशब्दः, अनन्तरं जातिवाचि विवक्षितमस्ति। तर्हि तत्रापि एवं ङीष् प्रत्ययः भवितुम् अर्हति। तदेव जातेः इत्यनुवृत्तेः पुंयोगे ङीषेव, जातेः इत्यपि अनुवृत्तेः, अनन्तरं पुंयोगे ङीषेव नृनरयोर्वृद्धिश्च इति गणसूत्रम् इति। तत्र नृ तथा नर इति शब्दयोः तत्र किं भवति, ङीन् प्रत्ययः भवति, अनन्तरं वृद्धिः च भवति। तदेव नृनरयोर्वृद्धिश्च। नृनरयोः, नृशब्दः, नरशब्दः, एताभ्यां
ङीन् प्रत्ययः अपि भवति तत्र पुनः वृद्धिरपि भवति इति उक्तं तत्र नृ तथा चकारात् ङीन् इति तत्र चकारग्रहणेन ङीन् इति अपि उक्तं तत्र तत्र नृशब्दात् किं भवितुमर्हति ऋण्येभ्यो ङीप् इति तत्र ङीपि प्राप्ते ङीन् भवति तत्र एवमस्ति खलु नृशब्दः अस्ति पश्यतु नृशब्दः भवति चेत् किं भवितुमर्हति अणसूत्रस्य कः लाभः नृ इति भवति चेत् ङीप् भवितुमर्हति खलु नृ इति शब्दः नृ इति प्रातिपदिकं भवति नृ इति ऋकारान्तप्रातिपदिकमस्ति ऋकारान्तप्रातिपदिकमस्ति चेत् तत्र किं भवितुमर्हति तत्र ऋण्येभ्यो ङीप् इति सूत्रेण ङीप् प्रत्ययः भवितुमर्हति वयं पठितवन्तः पूर्वं ऋण्येभ्यो ङीप् इति ऋकारान्तप्रातिपदिकमस्ति चेत् ङीप् प्रत्ययः भवति स्त्रीत्वविवक्षायां तर्हि तस्य बाधा भवति अनेन अत्र तु ङीप् ङीन् प्रत्ययः भवति इति एकः विषयः तदनन्तरं पुनः तेन सह तत्र नृ इत्यस्य वृद्धिरपि भवति वृद्धिरपि नृ इत्यस्य वृद्धिः भवति चेत् उरण्डपरः इति रपरत्वं तर्हि तत्र किं भवति नृ नार् इति भवति ना ना इति भवति ना ऋ इति भवति अनन्तरम् ई भवति नारी इति तत्र मिलित्वा किं भवति मिलित्वा नारी इति भवति नारी इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य लोपे तत्र किं भवति नारी इति भवति नारी इति भवति इति नृशब्दस्य विषयः तदनन्तरम् अपरः विषयः तत्र नुः स्त्री इति नारी नुः इति मनुष्यः नृ पुरुष नरस्य स्त्री इति द्वितीयमस्ति नरस्य स्त्री इति नरशब्दः नरशब्दादपि एवमेवं भवति नरस्य स्त्री इत्यर्थे नरशब्दादपि एवं भवति तत्र समानमेव भवति अन्य सर्वं समानं तर्हि नरशब्दाद् ई भवति चेत् तत्र वृद्धिः भवति तर्हि नार इति भवति अनन्तरम् ई भवति नार ई इति भवति नारी यस्यति च इति अकारलोपः तर्हि नार् इति भवति नार् इति भवति ना यस्यति च इति अकारलोपः नार् ई तत्र नारी इति भवति एवमेव अत्रापि भवति तस्मात् पुनः सुप्रत्ययः सुप्रत्यये सति पुनः तत्र नारी इति प्रथम एकवचनं रूपं भवति इति तत्र एतावत् अस्ति तत्र एतदेव तत्र रूपद्वयं तत्र द्रष्टव्यमस्ति किञ्चित् मनोवादिषु एतस्मिन् विषये चर्चा अस्ति अहम् इदानीं तद् स्किप् करोमि नृनरयोर्वृद्धिश्च इति गणसूत्रं नारी इति भवति तत्र इदानीम् एतत् समाप्य वयम् अग्रे गच्छामः यङश्चाप् इति अग्रिमं सूत्रं यङश्चाप् इति अग्रिमं सूत्रमस्ति तत्र यङः चाप् इति द्विपदं सूत्रं यङः चाप् इति द्विपदं सूत्रमस्ति तत्र यङन्तशब्दात् यङन्तात् प्रातिपदिकात् इत्यर्थः यङ् इति एक प्रत्ययः तु नास्ति यङ् इति प्रत्ययः नास्ति यङ् इति प्रत्ययान्तः तु न भवितुमर्हति तस्मात् तद् अन्ययोः द्वयोः प्रत्ययोः उपलक्ष्य तत्र एतद् दर्शयितुमस्ति तत्र प्रत्ययद्वयमस्ति ञङ् प्रत्ययः श्यङ् प्रत्ययः इति पश्यतु अत्र ञङ् इति प्रत्ययः श्यङ् प्रत्ययस्य सामान्यग्रहणम् इति अस्ति अर्थात ञङ् इति एकः प्रत्ययः तद्धितप्रत्ययः श्यङ् प्रत्ययः स्वार्थे तत्र एतयोः द्वयोः तत्र वस्तुतः ग्रहणम् एतेन करणीयम् अत्र ञङ् प्रत्ययेपि ञकारस्य इत्संज्ञालोपः भवति यङ् इति अवशिष्यते श्यङ् प्रत्ययेपि षकारस्य इत्संज्ञालोपः भवति तत्र यङ् इति अवशिष्यते इति तर्हि तत्र चाप् इति प्रत्ययः विधीयते अत्र चाप् चाप् प्रत्ययः प्रथमवारम् इदानीम् अपूर्वं नागतमासीत् तत्र टाप् अपि अभवत् डाब् अन्यतरस्याम् इति तत्र डाप् प्रत्ययः अपि जातः इदानीम् अत्र चाप् प्रत्ययः भवति एतत् तृतीयः प्रत्ययः स्वरनिमित्तमेव अन्यत् कोऽपि अन्यभेदः नास्ति इति भवन्तः अवगच्छन्तु तत्र स्वरनिमित्तं तत्र एतस्य प्रयोगः भवति
तर्हि षात्परः यः यज्ञ तदन्तात् चापु वक्तव्यः इति न क्षम्यताम् यङन्तात् प्रातिपदिकात् स्त्रियां चाप् प्रत्ययः भवति इति अस्ति तत्र सूत्रार्थः यङः चाप् इति यङन्तात् प्रातिपदिकात् यस्य प्रातिपदिकस्य अन्ते यङ प्रत्ययः भवति यङ इत्युक्ते पुनः एकवारं स्मारयामि ञङ् प्रत्ययः अथवा ष्यङश्च सामान्यग्रहणम् इति उक्तं तत्र यङन्तात् प्रातिपदिकात् स्त्रियां तत्र प्रत्ययः भवति इति अस्ति पश्यतु यङन्तात् स्त्रियां चाप् स्यात् इति ञङ्ष्यङोः सामान्यग्रहणम् इति अस्ति अर्थात् यङ् इत्यनेन कस्य ग्रहणं कर्तव्यं ञङ् प्रत्ययान्तशब्दस्य अनन्तरं ष्यङ् प्रत्ययान्तशब्दस्य इति तत्र सामान्यग्रहणम् आम्बष्ठ्या इति एकम् उदाहरणमस्ति कारीशगन्ध्या इति अपरम् उदाहरणमस्ति इति उदाहरणद्वयं तत्र अस्ति आम्बष्ठ्या इति तत्र अम्बष्ठ इति शब्दः अम्बष्ठ इति शब्दः अस्ति तत्र वैश्या स्त्री भवति वैश्या जाति तत्र वैश्या स्त्रियां ब्राह्मणद्वारा उत्पन्नः सन्तति अस्ति तद् वस्तुतः अम्बष्ठ इति शब्देन उच्यते वैश्या स्त्रियां पश्यतु अम्बष्टस्य अपत्यं स्त्री इत्यर्थः इति तत्र दत्तमस्ति तस्य शब्दस्य आशयः एवमस्ति अम्बष्टशब्दस्य अर्थः एवमस्ति अम्बष्ठो वैश्या द्विजन्मनोः इति अमरकोशः अस्ति अम्बष्ठो वैश्या द्विजन्मनोः इति तत्र अमरकोशः इति अस्ति तेन कारणेन तत्र अम्बष्टशब्दस्य अयम् अर्थः माता वैश्या स्त्री भवति पिता ब्राह्मणः भवति तयोः अपत्यम् अम्बष्ठ इत्युच्यते तत्र पश्यतु अत्र अम्बष्ट शब्दात् चाप् इति उक्तं तत्र एतस्यापि विषये किञ्चित् एकं पश्यतु भवन्तः अत्र एकवाक्यमपि अस्ति चकारः चितः इति अन्तोदात्तर्थत्वं तत्र चकारग्रहणेन चित् भवति चेत् अन्तोदात्तत्वं भवति तत्र पकारः चाप् इति पकारः तु हल्ङ्याभ्यो दीर्घात् इति सूत्रप्रवृत्त्यर्थं तत्र आबन्धत्वं भवति खलु चाप् आप् इति भवति पकारग्रहणम् एतद्द्वयं किञ्चित् मनसि स्थापयतु पकारः हल्ङ्याभ्यः इत्यत्र ग्रहणार्थः चकारः चितः इति अन्तोदार्थः इति तत्र एतस्य प्रयोगः भवति तत्र पश्यामः आम्बष्ठ्या इति शब्दः अम्बष्ठस्य अपत्यं स्त्री अम्बष्ठस्य अपत्यं स्त्री इत्यर्थे वृद्धेत् कोसलाजात् आन्यः इति तत्र सूत्रमस्ति वृद्धेत् कोसल इति ञङ् प्रत्ययविधायकं सूत्रं तत्र किमस्ति एकक्षणं पश्यामः वयम् एतदस्ति सूत्रमस्ति वृद्धेत् कोसलाजात् इति पश्यतु वृद्ध इत्थ कोसल अजादात् इति तत्र पञ्चमे एकवचने ञङ् प्रत्ययः भवति कोसल अजाद एतौ क्षत्रियवाचिनौ शब्दौ वृद्धसंज्ञकाः क्षत्रियवाचिनः शब्दः तथा च इकारान्ताः क्षत्रियवाचिनः शब्दाः इति तस्मात् अयं प्रत्ययः ञङ् प्रत्ययः भवति पश्यतु अत्र अयं प्रत्ययः भवति तर्हि तत्र नित् अस्ति ञङ् इति अस्ति ञकारः इत्यस्ति नित् अस्ति आदिवृद्धिः भवति तत्र आम्बष्ठ्य इति भवति तत्र वृद्धसंज्ञकम् इत्युक्त्वा अम्बष्ठशब्दः ञङ् अनुबन्धलोपः आदिवृद्धि तर्हि किं रूपं भवति तत्र आम्बष्ठ्य इति भवति आम्बष्ठ्य इति शब्दः भवति आम्बष्ठ्य एवं भवति पश्यतु आम्बष्ठ्य इति शब्दः भवति आम्बष्ठ्य इति प्रातिपदिकं
यङन्त प्रातिपदिकम् अस्ति इदानीम् एषः यङन्त इति प्रत्ययः ञङ आसीत् ञकारस्य लोपः जातः ङकारस्य लोपः अपि जातः तर्हि आम्बष्ठ्य इति भवति आम्बष्ठ्य आदिवृद्धि अम्बष्ठस्य अपत्यं स्त्री इत्यर्थे आम्बष्ठ्य इति प्रातिपदिकात् अनेन सूत्रेण तत्र कः प्रत्ययः चाप् प्रत्ययः भवति चाप् प्रत्ययः भवति चाप् प्रत्ययः भवति चेत् तत्र पश्यतु आम्बष्ठ्य शब्दात् किं भवति आ भवति सवर्णदीर्घः भवति सवर्णदीर्घे तत्र किं भवति आम्बष्ठ्या इति प्रातिपदिकं भवति आम्बष्ठ्या इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययस्य लोपे तत्र किं भवति अल्ङ्याभ्यो दीर्घात् इति सूत्रेण तस्य लोपः भवति चेत् तत्र पुनः आम्बष्ठ्या इति प्रयोगः भवति एतावदस्ति तस्य आम्बष्ठ्या इति एकम् उदाहरणमस्ति तर्हि एतत् ञङ प्रत्ययान्तशब्दस्य उदाहरणमस्ति तत्र प्रत्ययद्वयम् उल्लिखितमस्ति किमस्ति एकं तु ञङ प्रत्ययः अपरं तु श्यङ प्रत्ययः इति अस्ति श्यङ प्रत्ययः भवति चेत् तत्र तदपि उक्तमासीत् खलु तत्र पश्यतु तत्र श्यङस्य ग्रहणम् अस्ति तदर्थम् एकम् उदाहरणं दत्तमस्ति तत्र करीशगन्ध्या इति उदाहरणमस्ति करीशगन्ध्या इति तत्र तदर्थम् उदाहरणं दत्तमस्ति श्यङः उदाहरणं पश्यतु अत्र एतदस्ति पश्यतु करीशगन्ध्या इति करीशगन्धः इति शब्दः करीश इत्युक्ते तत्र किमस्ति गोबर इत्यर्थः यदा शुष्क गोबर इत्यर्थे करीश शब्दस्य प्रयोगः भवति शुष्क गोमयम् इत्युच्यते शुष्कः गोमयः तत्र करीशः तत्र करीश इति शब्दात् तत्र एवम् अर्थः एवं नास्ति प्रयोग नाम अस्ति करीशस्य इव गन्धः यस्य सः इति करीशगन्धः इति भवति करीशस्य इव गन्धः यस्य सः इति करीशगन्धः यदा तत्र यदा यः तत्र कुत्र कार्यं करोति तत्र गोष्ठे कार्यं करोति गोभिः सह तत्र कार्यं करोति तत्र तादृशजनानां विषये भवति स्यात् करीशस्य इव गन्धः यस्य सः करीशगन्धः इति तत्र करीशगन्धि इति तत्र उपमानाच्च इति सूत्रेण इकारान्तादेशः भवति तेन करीशगन्धिः इति तत्र पुरुषः भवति करीशगन्धिः पुरुषः इति भवति करीशगन्धिः इति करीशस्य इव गन्धः यस्य इति उपमानाच्च इति तत्र सूत्रमस्ति तेन सूत्रेण एवं प्रातिपदिकं भवति करीशगन्धि इति प्रातिपदिकं भवति करीशगन्धेः गोत्रापत्यं स्त्री करीशगन्धेः गोत्रापत्यं स्त्री इत्यर्थे तत्र करीश शब्दात् गोत्रापत्यं स्त्री इत्यर्थे अण् प्रत्ययः भवति तस्य स्थाने तत्र गोत्रार्थे तत्र किं भवति गोत्रापत्यम् इत्यर्थे अस्ति अणिञोरनार्षयोर्गुरूपोत्तमयोः श्यं गोत्रे इति एकं सूत्रमस्ति दर्शयामि सूत्रम् सूत्रमस्ति पुनरेकवारम् अणियोः अणि एकक्षणम् अणियोः इति अस्ति खलु मुद्रणे एकक्षणम् पश्यतु इदं सूत्रम्
अत्र दृश्यते भवतः पुरतः एतदेव सूत्रमस्ति अणियोः इति किं सूत्रमस्ति अणियोः अनार्षयोः गुरूपोत्तमयोः श्यङ् गोत्रे इति अस्ति इति सूत्रमस्ति एतेन सूत्रेण अत्र श्यङ् प्रत्ययः विधीयते गोत्रे यौ अणियौ विहितौ अनार्षौ तदन्तयोः प्रातिपदयोः गुरूपोत्तमयोः स्त्रियां श्यङ् आदेशः भवति इति तत्र श्यङ् आदेशः भवति श्यङ् आदेशः भवति इदानीं सूत्रस्य विवरणं न करिष्यामि अहं केवलं श्यङ् प्रत्ययः भवति इति भवन्तः जानन्तु कारणं तावान् इदानीं समयः नास्ति एतत् विवरणं कर्तुं तर्हि तत्र श्यङ् प्रत्ययः भवति अनेन श्यङ् प्रत्ययः भवति इति कृत्वा तत्र किमस्ति श्यङ् प्रत्यये तत्र अग्रे पश्यामः वयम् अस्माकं प्रक्रियायां करीशगन्धी इति शब्दः तस्मात् श्यङ् प्रत्ययः अनेन सूत्रेण यदा मया उक्त सूत्रेण श्यङ् प्रत्ययः भवति श्यङ् प्रत्ययः भवति श्यङ् प्रत्ययः भवति चेत् तत्र किं भवति षकारस्य लोपः भवति ङकारस्य लोपः भवति अत्र यङ् प्रत्ययान्तः अस्ति अत्रापि यङ् अस्ति षकारलोपे सति यङ् इति भवति तर्हि करीशगन्धी या इति तत्र एवं भवति करीशगन्धी या करीशगन्धी या इति भवति राइट करीशगन्धी या इति स्थिते तत्र करीशगन्धी यङ् इति आदिवृद्धि भवति आदिवृद्धि भवति चेत् आदिवृद्धि भवति अनन्तरं तत्र यस्येति च इति इकारस्य लोपः भवति तर्हि आदिवृद्धि अनन्तरम् इकारलोपः तर्हि तत्र किं भवति एतस्य कारीश आदिवृद्धि भवति दर्शयामि तत्र आदिवृद्धि भवति चेत् ककारः का इति भवति कारीश इति भवति गन्धि इत्यस्य इकारस्य लोपः भवति इकारस्य लोपः भवति चेत् कारीशगन्ध या इति भवति तत्र या इति भवति चेत् कारीशगन्ध्या इति भवति कारीशगन्ध्या इति प्रातिपदिकं भवति इत्युक्ते करीशगन्धेः अपत्यं स्त्री करीशगन्धेः अपत्यं स्त्री इत्यर्थे तत्र किं भवति करीशगन्धेः अपत्यं स्त्री इत्यर्थे करीशगन्ध्या इति कारीशगन्ध्या इति भवति कारीशगन्ध्या इति भवति चेत् तत्र तस्मात् चाप् प्रत्ययः भवति चाप् प्रत्ययः भवति चेत् तत्र किम् आ इति भवति करीशगन्ध्या आ इति भवति सवर्णदीर्घे तत्र कारीशगन्ध्या इति प्रयोगः भवति कारीशगन्ध्या इति प्रयोगः भवति तत्र एवम् अस्ति कारीशगन्ध्या इति तत्र प्रथमा एकवचनं रूपं भवति कारीशगन्ध्या इति प्रथमा एकवचनं रूपं भवति इति तदुदाहरणद्वयं तस्य अस्ति किमस्ति तत्र आम्बष्ठ्या इति एकम् उदाहरणम् अनन्तरं कारीशगन्ध्या इति अपरम् उदाहरणम् इति द्वयं तदनन्तरं तत्र इतोपि एकं वार्तिकमस्ति षाद्यञश्च आप्वाच्यः इति षाद्यञः इति अस्ति तत्र षात् इति षकारात् इत्यर्थः षकारात् परः यः यञ् तदन्तादपि चाप् इत्यर्थः इति अस्ति तत्र तत्र पश्यतु षकारात् परः यः यञ् तदन्तादपि चाप् इत्यर्थः इति तस्य वार्तिकस्य अर्थः षकारात् परः यः यञ् तदन्तादपि चाप् इति तत्र वार्तिकस्य अर्थः षाद् यञः चाप् वक्तव्या षकारात् परस्य यञः तदन्तं यञन्त प्रातिपदिकात् तत्र किं भवति स्त्रीलिङ्गे चाप् वक्तव्यम् इति अस्ति इति तस्य सूत्रस्य अर्थः तत्र शार्कराक्ष्य इति एकम् उदाहरणं दत्तमस्ति
शार्कराक्ष शब्दः शर्करा इव अक्षि यस्य सः इति अर्थे बहुव्रीहि समासः भवति। तत्र किं भवति शर्कराक्षि पुरुषः शर्करा इव अक्षि यस्य सः इति तत्र अक्ष्णोरदर्शनात् इति तत्र दर्शनभिन्नार्थे तत्र दर्शनमिति आशयः नास्ति खलु अक्षिः कस्यचित् पुरुषस्य विशेषणमस्ति तर्हि अच् प्रत्ययः भवति शर्कराक्षि इति शब्दः अस्ति शर्कराक्षि पुरुषः इति अस्ति तस्य अपत्यम् इत्यनेन तत्र गर्गादिगणे पठितः शब्दः एषः शर्कराक्षि शब्दात् यञ् प्रत्ययः भवति। एवं शर्कराक्षि इति प्रातिपदिकमस्ति तस्मात् यञ् प्रत्ययः भवति यञ् प्रत्ययः गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्ययः भवति तद्धितसूत्रमस्ति वयं जानीमः गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्ययः भवति। तर्हि अत्र पश्यतु क्षि इत्युक्ते तत्र किमस्ति क ष इ अस्ति तर्हि यञ् प्रत्ययः भवति यञ् प्रत्ययः ञकारस्य लोपः भवति ञकारस्य लोपः भवति चेत् तत्र पुनः यस्येति च इति अकारस्य लोपः अपि भवति। तर्हि शर क रा इति पर्यन्तं पश्यतु अनन्तरं तत्र किं भवति क भवति अनन्तरं ष भवति राइट ष भवति एतदस्ति तत्र एवं शर्कराक्ष अनन्तरं य शर्कराक्ष य अत्र पश्यतु शकारः शकारात् परं तत्र यञ् प्रत्ययः शकारात् प्रत्यये यञ् विहितः अस्ति तस्मात् चापु प्रत्ययः भवति इति अस्ति अनेन सूत्रेण। तत्र यदा शर्करा इति यदा चीनी इति यद् वदति शुगर् तादृश यदा गोल् यदि वर्तुलाकारस्य नेत्रे यस्य स्तः इत्यर्थे तत्र गोत्रापत्यस्त्री इति तत्र एवं प्रयोगः स्यात्। वयं न जानीमः यदा तत्र कस्मिन् अर्थे कस्मिन् काले शब्दानां प्रयोगः भवति परन्तु एवमेव शब्दः। तर्हि तत्र क ष इति अस्ति तत्र एवं प्रयोगः इतः चापु प्रत्ययस्य आ इति भवति चापु प्रत्ययस्य आ इति भवति। तर्हि शर्कराक्ष्य आ भवति सवर्णदीर्घे किं भवति शर्कराक्ष्या इति अस्ति शर्कराक्ष्या इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययस्य लोपे तत्र किं भवति शर्कराक्ष्या इति तत्र प्रातिपदिकं शार्कराक्ष्य इति अस्ति खलु तत्र आदिवृद्धिः अस्ति अहं तन्न लिखितवान् आदिवृद्धिः भवति नित् अस्ति इति कृत्वा तत्र किं भवति आदिवृद्धिः भवति इति कृत्वा शार्कर इति अस्ति मम मुद्रणे कश्चन दोषः एवं शार्कराक्ष्य राइट सुप्रत्ययस्य तत्र लोपे हल्यादिलोपे शार्कराक्ष्य इति अस्ति। तत्र इतोपि एकम् उदाहरणं तत्र दत्तमस्ति किमस्ति तत्र पौतिमाश्या इति एकम् उदाहरणं दत्तमस्ति एवमेव एकः शब्दः पौतिमाश्या इति अस्ति। पूतिः इत्युक्ते दुर्गन्धवान् इत्यर्थः पूतिः इत्युक्ते तत्र दुर्गन्धवान् इत्यर्थः भवति पूतिः इति दुर्गन्धवान् इत्यर्थः दुर्गन्धवान् इति माषः इति भवन्तः जानन्ति यदा दुर्गन्धयुक्त उडद् अस्ति तर्हि पूतिः माषः यस्य सः अर्थात् यस्य समीपं तादृशमस्ति पूतिः दुर्गन्धवान् माषः यस्य समीपमस्ति सः किं भवति दुर्गन्धवान् माषः यस्य सः इति पूतिमाषः इति भवति। तस्य अपत्यं स्त्री इत्यर्थे किं भवति यज्ञ प्रत्ययः भवति पूतिमाष शब्दः।
किमस्ति पूति माष पूतिमाष शब्दात् यञ् प्रत्ययः भवति गर्गादिभ्यो यञ् इति यञ् प्रत्ययः भवति आदिवृद्धिः भवति तर्हि तत्र रूपं भवति पौतिमाष्या इति रूपं भवति पौतिमाष्या इति रूपं आदिवृद्धि तत्र किं किं भवति आदिवृद्धि भवति चेत् किं भवति पौ इति भवति पौति इति अनन्तरं मा अनन्तरं ष ष इति भवति ष इति भवति तस्य यस्यति च इति अकारलोपः भवति यस्यति च इति अकारलोपः भवति चेत् ष भवति पौति माष इति षकारः तस्मात् य वयं पूर्वं षकारात् परं यङ् प्रत्ययः षकारात् परस्य यङ् प्रत्ययः अस्ति तत्र तर्हि तद् मिलित्वा किं भवति पौतिमाष्य इति शब्दः भवति पौति माष्य इति भवति पौतिमाष्य शब्दात् चापु प्रत्ययः तस्मात् पौतिमाष्य शब्दात् चापु प्रत्यये पौतिमाष्या इति भवति पौतिमाष्या इति भवति पौतिमाष्या शब्दात् सुप्रत्ययः सुप्रत्ययस्य हल्ङ्यादिलोपे तत्र किं भवति पौतिमाष्या इति रूपं भवति पौतिमाष्या इति भवति पौतिमाष्या इति तत्र एवं प्रथम एकवचनं एतावदेव तत्र वक्तव्यमस्ति इदं तेन एतद् वार्तिकं तत्र समाप्तं तेन सह इदं सूत्रमपि तत्र समाप्यते किं सूत्रमस्ति यङ्श्चाप् इति सूत्रं तत्र शाद्यञश्चाप् वाच्यः शर्कराक्ष्या पौतिमाष्या इति तत्र वार्तिकस्य अर्थः मया प्रतिपादितः षकारात् परः यः यञ् तदन्तादपि चाप् इत्यर्थः इति उक्तम् शर्कराक्ष्या शर्कराक्षस्य अपत्यं स्त्री पौतिमाष्या पौतिमाक्षस्य तत्र अपत्यं स्त्री इत्यर्थः भवति गर्गादिभ्यो च उभयत्र यञ् भवति इति तत्र अग्रिमं सूत्रमस्ति आवट्याच्च इति सूत्रमस्ति आवट्याच्च इति सूत्रमस्ति तत्रापि चापु प्रत्ययः विधीयते तत्र अस्मात् चाप् स्यात् इति उक्तम् आवट्याच्च अस्मात् चाप् स्यात् इति उक्तम् आवट्याच्च आवट्यात् च इति अस्ति तत्र एकः शब्दः अस्ति अवटस्य अपत्यम् अवटस्य अपत्यम् इत्यर्थे अवटस्य अपत्यम् इत्यर्थे कः शब्दः गर्गादिभ्यो यञ् तर्हि आवट्य इति शब्दः भवति आवट्य अवटस्य अपत्यम् इत्यर्थे गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्यये आवट्य शब्दः भवति आवट्य आदिवृद्धि तत्सर्वं भूत्वा तर्हि यञन्तं भवति च इति सूत्रेण तत्र यञन्तमस्ति यञन्तशब्दः एषः तद् सर्वं तत्रतमेव अस्ति यञन्तशब्दः भवति इति वयं जानीमः यञश्च इति सूत्रेण तत्र ङीप् प्रत्ययः भवितुमर्हति पूर्वविषयेपि एवमेव यञन्तशब्दानां किमस्ति यञश्च इति सूत्रेण तत्र किं भवति यञश्च इति सूत्रेण ङीप् भवितुमर्हति तस्य बाधा भवति अनेन किं भवति चाप् भवति अत्र यञश्च इति सूत्रं वयं पठितवन्तः तर्हि तस्य बाधा भवति चेत् अत्र किं भवति यञश्च इति सूत्रेण तत्र ङीप् प्रत्ययः भवितुमर्हति तं बाधित्वा अत्र चाप् प्रत्ययः भवति अवटः इति कश्चन पुरुषः तस्य यदा अवट इति वस्तुतः किमस्ति अवट इति कः अस्ति इत्युक्ते एवमस्ति यः एतद् वदति ब्लाक् मैजिक् इत्यादिकं वयं वदामः खलु जादू इत्यादिकं कृत्वा यः उपजीविकां करोति सः अस्ति जादूगार् इति सः जादूगरः यतः भवति जादूगर् इति यः वदति सः अस्ति कः अवटः इति एवं मेजिशियन् एवं सः अस्ति अवटः
तर्हि अवटस्य अपत्यम् आवट्य अवटस्य अपत्यम् आवट्य इति अस्ति। तर्हि किं भवति एवमेव साधारणं तत्र किमपि नास्ति। पश्य विषयः एवम् अस्ति तत्र ङीपु प्रत्ययः भवितुमर्हति स्म तं बाधित्वा अत्र किं भवति चापु प्रत्ययः भवति। तर्हि अवटस्य अपत्यम् इत्यर्थे कः शब्दः यञ्प्रत्ययः तत्र आवट्य इति भवति। प्रातिपदिकादेव करोमि आवट्य इति भवति। आवट्य इति अस्ति। एवमस्ति आवट्य इति शब्दः। आवट्य शब्दात् चापु प्रत्ययः भवति चेत् आवट्य आ इति भवति। आवट्य आ इति अस्ति। आवट्य आ इति स्थिते तत्र सवर्णदीर्घे तत्र आवट्या इति भवति। आवट्या इति अस्ति। आवट्या इति भवति। तर्हि इदं प्रातिपदिकम् आवट्या इति। तस्मात् सुप्रत्ययस्य पुनः सुप्रत्ययस्य लोपे तत्र किं भवति आवट्या इति भवति। एवम् इदानीम् एतत् समाप्तम्। अत्र आवट्या इति अस्ति। इति तत्र आवट्या च इति अवटशब्दः गर्गादिः आवट्या इति उच्यते। तावद् एतस्य विवरणं तत्र समाप्तम्। इति आवट्या इति प्रथम एकवचनं रूपम्। वयम् अग्रे गच्छामः। इदम् एकम् अधिकारसूत्र इतोपि वस्तुतः सूत्रद्वयमस्ति। एतत् सूत्रद्वयमपि वयम् अद्य समापयामः। तेन इदं प्रकरणम् अद्य समाप्तं भवति। तद्धिताः इति अधिकारसूत्रं तद्धितप्रकरणेन सह सम्बन्धितमस्ति। वस्तुतः एतेन सह एतस्य अधिकसम्बन्धः नास्ति। एतद् वस्तुतः अग्रिमसूत्रनिमित्तं तत्र अनुवृत्तिनिमित्तम् अत्र अस्ति। वस्तुतः अत्र एतस्य वस्तुतः आवश्यकता नास्ति। आपञ्चम परिसमाप्तेरिदम् अधिकारोऽयम् इति चतुर्थाध्यायस्य प्रथमपादस्य सप्त एतत् आरभ्य षड्सप्ततितम सूत्रादारभ्य पञ्चमाध्यायस्य समाप्तिपर्यन्तं तत्र तद्धितः इति अधिकारः भवति। तद्धिताधिकारः भवति। तद्धितप्रकरणं ये पठितवन्तः भवन्तः जानन्ति। अधिकारसूत्रमस्ति कियत्पर्यन्तं पञ्चमाध्यायस्य समाप्तिपर्यन्तम्। इत्युक्ते तद्धितप्रकरणमस्ति। पूर्णं दीर्घं प्रकरणमस्ति तद्धितप्रकरणम् इति अष्टाध्याय्यां। पश्यतु अत्र 4173 इति आरभ्य कियत्पर्यन्तं भवति तद् आपञ्चमसमाप्तेः इति तावत्पर्यन्तं तस्य अधिकारः भवति। तेन तावत्पर्यन्तं तस्य विवरणम् अस्ति। तद् अत्र वस्तुतः आवश्यकता नास्ति। कारणम् अत्र अग्रिमसूत्रे लिङ्गविशिष्टपरिभाषया सिद्धे तद्धिताधिकारः उत्तरार्थः इति उक्तमस्ति। तद्धिताधिकारः वस्तुतः अत्र आवश्यकता नास्ति इति तेन कारणेन इदं सूत्रं ज्ञातव्यं। तद्धिताः इति आपञ्चमपरिसमवक्ष्यमाणाः प्रत्ययाः तद्धितसंज्ञकाः प्रत्येतव्याः इति तस्य आशयः। अग्रे ये प्रत्ययाः भवन्ति ते सर्वे प्रत्ययाः तद्धितप्रत्ययाः इति ज्ञातव्याः इति। वक्ष्यमाणाः प्रत्ययाः वक्ष्यमाणाः इति तत्र कुत्र अस्ति भवन्तः पश्यन्तु। बालमनोरमायाम् अस्ति सूत्रार्थः। वक्ष्यमाणाः प्रत्ययाः तद्धितसंज्ञकाः प्रत्येतव्याः इति अधिकारसूत्रमेतत्। उत्तरावधिम् आह आपञ्चम इति। तर्हि इतः आरम्भः अन्तः कुत्र अस्ति इति उत्तमावधि। उत्तरावधि इत्युक्ते अन्तिमः भागः। अन्तिमं कुत्र अस्ति इति तत्र आपञ्चमपरिसमाप्तेः इति तस्य विवरणमस्ति। एतावत् पर्याप्तम्। इदानीम् एतस्मिन् प्रकरणे अन्तिमं सूत्रं यूनस्तिः इति सूत्रमस्ति। यूनस्तिः इति एतत् सूत्रम् अजाद्यदष्टाप् स्त्रियामित्यारभ्य यूनस्तिः इति पर्यन्तं तत्र किमस्ति स्त्रीप्रत्ययप्रकरणमस्ति। पश्यतु यूनस्तिः। यूनः तिः इति द्विपदं सूत्रं। यूनः तिः इति द्विपदं सूत्रं। तत्र किम् अस्ति वक्तव्यं
युवन् शब्दात् स्त्रियां स्त्रीत्वविवक्षायां तिः इति प्रत्ययः भवति। वयम् अष्टप्रत्ययान् पठितवन्तः। के प्रत्ययाः? टाप् डाप् चाप् ङिप् ङिष् ङीन ऊङ ति इति अन्तिमः। तत् केवलम् एकत्रैव तस्य प्रयोगः। युवन् शब्दात् तत्र प्रयोगः भवति। युवन् शब्दात् ति प्रत्ययः स्यात् स च तद्धित इति तत्र उपसर्जन भिन्न युवन् शब्दात् स्त्रीत्वं द्योतयितुं ति इति तद्धित संज्ञकः स्त्री प्रत्ययः विधीयते इति अस्ति। उपसर्जन भिन्न युवन् शब्दात् स्त्रीत्वं द्योतयितुं ति इति तद्धित संज्ञकः स्त्री प्रत्ययः विधीयते। युवन् इति नकारान्तः शब्दः। पश्यतु, युवन् इति वस्तुतः तत्र ऋण्येभ्यो ङीप् इति ङीप् प्रत्ययः भवितुमर्हति। नकारान्त प्रातिपदिकमस्ति खलु, तेन कारणेन तत्र युवन् शब्दात् नकारान्तत्वात् ऋण्येभ्यो ङीप् इति ङीप् भवितुमर्हति। तस्य किं भवति? तत्र ऋण्येभ्यो ङीप् तं बाधित्वा तस्य अपवादरूपेण ति प्रत्ययः विधीयते। ति प्रत्ययः विधीयते। युवन् तत्र युवन् इति शब्दः, तस्मात् तत्र युवन् शब्दात् ति प्रत्ययः स्यात् स च तद्धितः इति कौमुद्यां तद्धितसंज्ञकः अपि अस्ति। तत्र तद्धितसंज्ञकः भवति इति कृत्वा तत्र कृत्तद्धितसमासाश्च इति सूत्रेण अत्र प्रातिपदिकसंज्ञा प्राप्नोति इति तस्य आशयः। अर्थात् तद्धितसंज्ञा विधानेन अत्र कः लाभः? तत्र कृत्तद्धितसमासाश्च इति सूत्रेण तत्र एतद् भवति इति। परन्तु तस्य आवश्यकता नास्ति। कारणं तत्र एवम् अस्ति, लिङ्गविशिष्टपरिभाषया प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति अस्ति। यत्र प्रातिपदिकस्य ग्रहणं भवति, लिङ्गविशिष्टस्य ग्रहणं भवति, स्त्रीलिङ्गस्यापि ग्रहणं भवति इति परिभाषानुसारं तत्र तद्धिताधिकारस्य अत्र आवश्यकता नास्ति। तर्हि किमर्थं पुनः तद्धिताधिकारः कृतः अत्र? तद् उत्तरार्थम् इति। अग्रे यानि सूत्राणि भवन्ति तेषां सूत्राणां कृते तद् अत्र कृतम् इति एकं मतं तत्र उपस्थापितमस्ति। एनिवे, तत्र प्रक्रिया तु तत्र एवमस्ति। काशिकायां युवन् शब्दात् प्रातिपदिकात् स्त्रियां ति प्रत्ययः भवति इति तत्र ङीपः अपवादः इति अस्ति। सिद्धान्तकौमुद्यां युवन् शब्दात् ति प्रत्ययः स्यात् स च तद्धितः इति एतदपि उक्तमस्ति। तर्हि युवन् शब्दात् स्त्रियां ति प्रत्ययः भवति। प्रक्रिया तु अत्रैव दत्ता अस्ति, तेन कारणेन मया विशेषतया करणीयं नास्ति, तथापि लिखामि। यु व इति अस्ति, युवन् इति अस्ति मूलतः। तस्मात् अनेन सूत्रेण ति प्रत्ययः भवति। ति प्रत्ययः भवति चेत् तत्र किं भवति? नकारस्य न लोपप्रातिपदिकान्तस्य इति सूत्रेण तत्र लोपः भवति। तर्हि युव इति भवति, ति इति भवति, युव ति इति भवति। युव ति इति भवति चेत् तस्मात् सुप्रत्ययः भवति। सुप्रत्ययः भूत्वा तस्य ऋत्वे विसर्गे एवं रूपमस्ति, युवति युवतिः इति रूपमस्ति इति। अनुपसर्जनादित्येव अस्ति अत्रापि। तस्मादेव अनुपसर्जनादीति तत्र नियमः अस्ति इति कृत्वा यत्र युवन् शब्दस्य उपसर्जनत्वं भवति, युवसर्जनस्य उपसर्जनत्वं यत्र भवति, अर्थात् गौणार्थः यत्र भवति, तत्र तु किं न भवति? तत्र तु अयं प्रत्ययः न भवति। यदा पश्यतु, बहवः युवानः यस्याः सा, बहु युवा इति भवति। बहु युवशब्दात् तत्रापि युवान् शब्दः अस्ति, परन्तु तत्र ति न भवति। किमर्थं? तत्र युवानः इति शब्दः गौणः, उपसर्जनमस्ति। बहवः युवानः यस्य सा इति बहुयुवा इति अस्ति, बहुयुवा इति भवति। तत्र उपसर्जनत्वम् अस्ति इति कृत्वा ति प्रत्ययः न भवति। सूत्रे अनुपसर्जनात् ति प्रत्ययः इति नियमः अस्ति। अनुपसर्जनात् अस्ति। अत्र मुख्यार्थः भवति तत्रैव भवति। अत्र बहवो युवानो यस्या सा इत्यत्र गौणः अस्ति, बहुव्रीहिसमासः। बहुव्रीहिसमासे तु गौणता भवति, तेन कारणेन तत्र तु न भवति इति तावत् उक्तम्। परन्तु भवन्तः अन्यत्र रूपं दृष्टवन्तः, दीर्घ ईकारान्त युवती इति रूपमपि भवन्तः दृष्टवन्तः स्युः। तत्र पश्यतु, युव एवमपि रूपमस्ति,
युवती इति अस्ति, युवती युवत्यौ युवतयः इति तत्र एवमपि रूपम् अस्ति, युवती इत्यपि दृश्यते। तस्य कथं रूपं भवति इत्युक्ते तत्र किं भवति, तत्र वस्तुतः अयं भिन्नः शब्दः। तत्र किमस्ति, यु इति तत्र धातुः अस्ति, यु धातोः तत्र शत्रुप्रत्ययः भवति, शत्रुप्रत्ययान्तः शब्दः एषः। यु यु इत्यस्मात् तत्र शत्रुप्रत्ययः भवति। शत्रुप्रत्ययः भवति चेत् लटः शतृशानजो अप्रथमा समानाधिकरणे इति तत्र शत्रुप्रत्ययः भवति। शत्रुप्रत्ययः भवति चेत् तत्र किं भवति, अदादिक शप् तस्य लुक्लोपः, उकारस्य पुनः आदेशः भवति ड्वङ् इति, ङ्वङ् इति वाक्यम्, उकारस्य स्थाने आदेशः भवति उवङ् आदेशः भवति, उवङ् रैट्, उवङ् आदेशः भवति चेत् तत्र किं भवति, एवं भवति, युव इति उवङ् आदेशे शत्रु इति तत्र युवत् इति भवति, युवत् इति अस्ति, युवत् इति शब्दः भवति, प्रातिपदिकं भवति, यु शत्र तत्र उवङ् आदेशे युवत् इति भवति। युवत् इति भवति चेत् तत्र युवत् इति उगित् अस्ति, युवत् इति शब्दः शत्रु ऋ इत्यस्ति खलु, ऋ अस्ति इति कृत्वा उगित् अस्ति, उ ऋ ऋ, तत्र वयं जानीमः उगित् इति, उगितश्च इति सूत्रेण तत्र किं भवति, उगितश्च इति सूत्रेण तत्र ङीप् प्रत्ययः भवति, उगितश्च इति सूत्रेण ङीप् प्रत्ययः, ङीप् प्रत्ययः भवति चेत् ङीप् प्रत्ययः भवति, ङीप् प्रत्ययः भवति चेत् किं भवति, प्रातिपदिकं यु वा ती इति प्रातिपदिकं भवति, युवती इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः भवति, सुप्रत्ययस्य लोपे युवती इति, ङीप् प्रत्ययान्तः शब्दः युवती इति भवति, तिप् प्रत्ययान्तः शब्दः तिः युवतिः इति भवति। इति तत्र उभयता अपि रूपाणि सन्ति इति। युवती इति तु यौतेः शत्रन्तात् ङीपि बोध्यम् इति अस्ति, पश्यतु अत्र, युवती इति तु यौतेः शत्रन्तात् ङीपि बोध्यम् इति तत्र अस्ति। एतावदेव वक्तव्यम् अस्ति। इदम् इति स्त्रीप्रत्ययप्रकरणं समाप्तम्। शांति मंत्रेण प्रलंकुमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।